मयः चिन्मयः त्वं सच्चिदानन्ददेसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो सर्वं जगदिदं तत्यो जायते सर्वं जगदिदं तत्योतिष्ठति सर्वं जगदिदं त्वयि लयमीष्यति सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीता त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलाधार तृतीयात्मा त्वं योगिनो ध्यान्ति नित्या त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रास्त्वम् इन्द्रास्त्वमग्निः त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमा त्वं भूर्भुवः स्वरूपः ॐ गणादिपूर्वोचारिवर्णादि तदनन्तरः परतरः धारिणीरुदरं मनुद्रूपं गकारः पूर्वरूपम् आकारो मध्यमरूपानुस्यारा शान्तिरूपं विद्युद्रूपं नादाशन्दानं सहिता सन्धि षैढा गणेशविद्यानि